என்னது படிக்காது The prayer सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम् अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम् ஒரு ஸ்லோகம் படிச்சுட்டே போங்கம்மா. பண்ணுங்கம்மா. தியான ஸ்லோகம்லாம் வேண்டாம், கரெக்டா இதை பண்ணாத ஃபுல்லா போயிடும். ஸ்ரீபதியும் பிரணகத்யான் ஸ்ரீராமோதம் பாலகாண்டக ஸ்ரீபதிம் பரிப்ரணிபத்யாகும் श्रीवत्साङ्कितवक्षसं श्रीरामोदन्तमख्यासि श्रीवाल्मीकि प्रकीर्तितम् पुत्र रावणो नाम रक्षतः आसीत् अस्य अनुजो शास्ताम् कुम्भकर्णो विभीषणो நெக்ஸ்ட் தலைமையில் இருக்காங்கல்ல, இல்லையே வரலையே இன்னும். நீங்க படிச்சீங்க போங்கம்மா, வேண்டாம் ஜாயின் படிப்போம். சேத்து தீவ்ரேன தபசா பிரத்யக்ஷீகிருத்ய வேஷசம் பவ்விதேச்ச வராநிஷ்டான் ஆத்மா சாஸ்திதவச்சலாத் ராவண மானுஷாத்யே அவஸ்யம் தயா தயா அதானுஜகம் नित्यवद्वेद्यया निद्राम् कुम्भकर्णो त्रिनीतम् विभीषणो विष्णुभक्तिं वव्रे सत्त्वगुणान्वितः तेऽप्येतान् वरान् दत्त्वा तत्रैवान्तर्गते प्रभुः. ரெண்டா ஒன்னொரு ஸ்லோகமா? அதிபம் லங்காபுரே புஷ்பகம் படிங்க. ஆளுமேல சொல்லவா? யாது தானாஸ்ததः சர்வே ரசாதலநிவாசினः दशाननं समाचित्य लङ्कां च सुगमावचन् वसोदरीमयसुतां परिणीय गुणान्वितः तस्यात्पादयामास मेघनादाव्यसंस्तुतम् तथां रसदलां शैव इत्यर्थसुरावणः लोहान् क्रमयन् सर्वान् भारतविलासिनिः दूषयन् वैदिकं कर्म द्विजानर्तयति स्म सः आत्मजेन तदो युद्धे वासवं चाप्य पीडयत् तदीयतरुरत्नानि पुनरानाप्य किङ्करैः स्थापयित्वा तु लङ्कायाम् अवसच्च विचिराय सः ततस्तस्मिन् अवसरे विदादानं विवोक्तः उपकं योत्थिरे सर्वं रावणस्य विचेष्टितम् तदा कर्णसुरैः साकं प्राप्य दुग्धोदधेस्तटं तुष्टावच कृषिकेशं वितादा विविधैः स्तवैः आविर्भूयात् दैत्यादिः पप्रच्छ स विस्मितामहं किमर्थम् आहतो विद्वं शाकं देवगणैरिति ततो दशाननात्मीनां
अजस्तस्मै निवेदयत् तत्र गोवाच्यसाधारं तस्यं पिष्टरसोऽहम् अलम्बयेनात्वयोने गच्छ देवगणैः सह अहं दाशरथी भूत्वा अनिष्यामि दशाननम् आत्मा चैत्यसुरा सर्वे भूमौ वानररूपिणः जायेरन्मम साहाय्यं कर्तुं रावणनिग्रहे एवमूर्ताविदाचारां तत्रैवान्ततरे प्रभुः तस्मयोर्कीर्तनैः समं पायत्रिहिष्टदिः अजीजन तदः चक्रो वालिनं नाम वानरं सुग्रीवम् अपि मार्ताण्डो हनुमन्तं च मारुदः पुरैव जनयामास जाम्बवन्तं स पद्मजः एवमन्ये च विबुधाः कवीन् जनयन् बहून् तथो वानरसन्तानाम् आदिपरिवृतोद्भवत् अभिभिर्अखिलैः सहं किष्किन्धास्य उवास आसीदशरथो नाम सूर्यवंशो अध पार्थिवः पार्यास्तिसोऽपि लब्धवासो दासुलभेन सन्ततिम् तदः सुमन्त्रवसनात् ऋक्ष्यशृङ्गं च भूपतिः आनीय पुत्रकामेष्टिम् आरेपे स पुरोहितः अधा अग्निरुद्धिः सच्चित् गृहीत्वाय संसर्वम् एतत्पाशाय पत्नीत्वम् इत्युक्त्वा अतान्तुवाय सः तद्गृहीत्वा तदैवासो पत्नीः प्रासयत्युत्सुकः ताक्ष तत्प्राशनाद्येव नृपात् गर्भमधारयन् पूर्णे काले अरे कौसल्या सज्जना भोजभास्करम् अजीजनत् रामचन्द्रं कैकेयी वरदं तदा ततो लक्ष्मणशत्रुघ्नौ सुमित्रा अजिजनसुधौ अपादयत् पिता तेषां घातकर्मस्त्रिहं सुधैः तदो ववृत्रे अन्योन्यं स्निग्धाश्च चत्वार एव ते स्निग्धाश्चत्वार एव ते सकलासु च विद्यासु नैपुण्यमपि लेभिरे तदा कदाचित् आगत्य विश्वामित्रो महामुनिः ययासे यज्ञराक्षायं यज्ञरक्षार्थं रामं शक्तिधरोपमम् वसिष्ठस्वचनातमं लक्ष्मणेन समन्वितं वृक्षेण उभतिस्तस्य कौशिकस्य करे ततो तौ गृहीत्वा तदो गच्छन् बलामधिबलां तदा अश्राणि च
अस्त्राणि च समग्राणि ताभ्याम् उपदिदेशसः उपदिदेशसः गच्छन् सः निजो रामः कौशिकेन प्रचोदितः ताडकामवधीत् धीमान् लोकपीडयन् तत्पराम् ततः सिद्धाश्रमं प्राप्य कौशिकः सह राघवः अस्परं च समारेवे राक्षसास्य समागमन् राघवस्तु तदो अस्त्रेण क्षिप्त्वा मारीचमर्णवे सुबागो प्रमुखान् गत्वा यज्ञं चापालयन्मुनेः कौशिकेन ततो रामो नीयमानसहानुजः अकल्याशापनिर्मोक्षं कृत्वा सम्प्राप्य मैथिलीम् जनकेन क्षितो रमः कौशिकेन प्रचोदितः सीता निमित्तत्वानीतं प्रपञ्च तनुरैः परम् तदो दशरथं दुदैः आनाय्य मिथिलाधिपः रामादिभ्यस्तदस्तेभ्यः सीतात्याः कन्यका तदै तदो कुरुनियोगेन क्रुधो उद्वाहसहानुजः राघवो निर्ययो तेन जनकेनोरुमानितः तदा कर्णय तनुर्भङ्गम् आनन्दं रोषभीषणं विजेत्य भार्गवं रामम् अयोध्यां प्रावराघवः ततः सर्वजनानन्दं कुर्वाणशोष्ठितैः स्वकैः ताम् अत्युवास काकुत्स्थः सीतया सकितः शुकम् इति श्रीरामोदन्ते बालकाण्डः समाप्तः। अयोध्याकाण्डः एतस्मिन्नन्तरे गीतं मातुलस्य युधाजितः प्रययो भरतः प्रीतः शत्रुघ्नेन समन्वितः ततः कृतिभिः साहं तन्त्रयेत्वा स भूपतिः अभिषेकाय रामस्य समारेव मुदान्वितः कैकेयी तु महिभालं मन्तरातुषिदाशया भरद्वयं पुरा दत्तं व्ययाचे सत्यशङ्करम् वनवासाय रामस्य राज्याप्त्यै परदस्य च तस्य परद्वयं कृच्छम् अनुज्ञे महीपतिः रामां तथैव कैकेयी वनवासाय सादिशत् अनुज्ञाप्य कुर्वन् सर्वान् निर्गयौ च गणायतः दृष्ट्वा तं निर्गतं सीता लक्ष्मणशा अनुजग्मतुको संयज्ञ स्वगृहात् सर्वे पौराचानु ययोजितं वञ्चयित्वा कृशान् पौरान् निद्राणं निशिराहुवः वाक्यमानं सुमन्त्रेण रथमारोग्य चाहमत् सिंहपुरीं तत्र सिंहेव पुरीं गत्वा
गङ्गापूलेदराघवः गृहगुहेन तत्गृह तत्र निशामेघमुभाससत सारथिं सन्निमन्त्रा सन्निमन्त्र्यासौ सीता लक्ष्मण संयुतः गृहेणानितया नावा सन्ततार च जाह्नवीम् भरद्वाजमुनिं प्राप्य तं नत्वा तेन सत्कृतः राघवस्य निर्देशात् चित्रकूटे वसत्सुखम् अयोध्यां जगतो गत्वा सुमन्त्रक सोह विप्लव विह्वलः राज्ञे न्यवेदयत् सर्वं राघवस्य विशेषितम् तदा कर्णसुमन्तोक्तं राजा दुःखविमूढतिः राम रामेति विलपन् देहं त्यक्त्वा दिवं ययौ मन्त्रिणस्तु वसिष्ठोक्त्या देहं संरक्ष्य भूपतेः दूर्दैरानाययामासुः वरदं मातुलालयत् भरतस्त्वं श्रुत्वा पितरं कैकेयीकिरा संस्कारदेशकाराख्य यदावीति सहानुजः अमात्यैच्युत्यमानोऽपि करेक्टा मैडम राज्याय भरत இல்ல அது கரெக்டா அமாத்யைச்ச யுத்யமானோபி राज्याय भरतस्तदा वनायैव ययौ रामम् आनेतुं नागरैः सह स गत्वा चित्रकूटस्थं रामं चीरजटाधरं ययाचं रक्षितुं राज्यं वसिष्ठोद्विजैः सह चतुर्दशतमानीत्वा नरैष्यां त्यकं पुरीं युद्ध्वा पादुके दत्त्वा संग्रामः प्रत्यापयत् गृहीत्वा पादुके तस्मात् भरतो दीनमानसः नन्दिग्रामे स्थितस्ताभ्यां ररक्ष च वसुन्धराम् राघवस्य गिरेस्तस्मात् गत्वा स्त्रीं तत्पत्नीषु तदा प्रीतां भूषणैश्वैरभूषयत् उभेत्वादु निशामेकाम् प्रभेदस्य राघवः विशेषदण्डकारण्यं सीतालक्ष्मण संयुतः इति रामोदण्ड अयोध्याकाण्डः समाप्तः व्रजन् वनेन काकुस् अथ आरण्यकाण्डः व्रजन् वनेन काकुस्थो विरातं वितिचोदितं सतारानुजप्यात्मानं सदारानुजमात्मानं हरन्तमवधीत्तदा शरभङ्गाश्रमं प्राप्य स्वर्गतीं तस्य वीक्षुषः प्रतिज्ञे राक्षसानीं वधं मुनिभिरर्चितः वधं करेक्टा मैडम अदे
वदं मुनिभिरर्चितः सुदीक्षणं च धनञ्जानेन भूषितः अगस्याश्रमं प्राप्य तं नाम रघुत्तमः रामाय वैष्णवं चापं येन्द्रं तूनियुगं तदा ब्राह्मणं छात्रं च स्वङ्कं च प्रददो कुम्भसम्भवः ततः स गच्छन् काकुत्स्थः रामागम्य जटायुषं वैदेह्याख्यापालनायैनं श्रद्धे पितृवल्लभम् ततः पञ्चवटीं प्राप्य लक्ष्मणनिमित्तिदां अर्णशालाम् अत्युत्वास सीताया सहितः सुखम् सीतया सहित सुखम् तत्राप्येयत् कदा रामं बव्रे शूर्पणखापिका तन्निरस्ता लक्ष्मणं च बव्रे सोऽपि निराकरोत् राममेव ततो बव्रे कामार्थं कामसन्निभं पुनश्च स्वीकृता तेन सीताम् ऐत्रवदृशा लक्ष्मणेन तदा कृतवननापिका साधु जनस्थानां सरायै तदा कर्णयस्वरः कृतो राघवं हन्तुमाययौ दूषणात्रिशिरो मुख्यैः यादुधानैः समन्वितः दक्षिणं लक्ष्मणे सीतां निधाय रघुनन्दनः करं सहानुगं संख्ये जघान लघुविक्रमः ततः शूर्पणः गत्वा लङ्कां सोगसमन्विता यवेदयत् रावणाय वृत्तान्तं सर्वमादितः तच्छ्रुत्वा रावणः सीतां हर्तुं कृतमतिस्तदा मारीचस्याश्रमं प्राप्य साहाय्ये तमचोदयत् सोऽपि स्वर्णमुखे भूत्वा सीताया प्रमुखे सातुतं मृगम् आकर्तुं भर्तारं समयाचत अय्यं च लक्ष्मणं सीतां चिदं रघुनन्दनः अङ्गच्छन् मृगं पूर्णं दवन्तं गाननान्तरे दिव्यादश मृगं रामः च निजं रूपमातिस्ततः हासीते लक्ष्मणे रूपमास्तितः हासीते लक्ष्मणेत्येवं रुतन् प्राणान् समत्यजत् एकता कर्णय वैदेह्य लक्ष्मणाशोभितो दृशं तत्रक्षं देवता प्राप्तिके प्रययो राघवान्तिकम् तदन्तरं
साक्य रावणायदे भूपस्तां गृहीत्वा प्रययो गणेन मुदान्वितः तदा जडायुरालेख्य नीयमानां तु जानकीं प्राहरद्रावणं प्राप्य तुण्डपक्षन नखैर्वृषं चित्वैनं चन्द्रहासेन यादयित्वा च भूतले गृहीत्वा रावणसीतां प्राविशन् निजमन्दिरम् अशोभवनिका मध्ये संस्थाप्य जनकात्मजां रावणो रक्षितुं सैनां नियुञ्जोज निशास्तरिः हत्वा रामस्तु मारीचम् आगच्छन्ननुजोरितां वार्तामाकन्य दुःखार्तः पर्णशालामुपागमत् दृष्ट्वा तत्र वैदेही विचिन्वानो वनान्तरे साहानुजो घृतराज्यं छिन्नपक्षं ददर्शसः तेनोक्तं जानकी वार्तां दृष्ट्वा पश्चान्मृतं शतं दत्त्वा तापानुजो रामः तस्मो उदक्रियाम् nothing आत्मनो अभिभङ्गं पश्चात् कुर्वती पति लक्ष्मणः अयोमुखीं सहाराशु कृतश्रवणनासिकाम् गृहे दौ तवन्तेन बुद्धौ ज्ञेयं कृतदा ददस्वयाचिदौदेन तस्येयं देहदुच्छदौ तात् दिव्याकृति भूत्वा रामं सीतौ उपलभ्यये सुग्रीव मुख्यस्थं याकीत्वादिवं ययौ सदगप्रीतो बहुश्रेष्ठः आदिपूजितः पश्चात् बम्बां प्राप्य लक्ष्मणः इति सावोदन्त अरण्यकाण्डः समाप्तः अथ किष्किन्धाकाण्डः हनुमानद सुग्रीवनिर्दिष्टो रामलक्ष्मणौ प्राप्य श्रुत्वा तु वृत्तान्तं तेन तौ समयोचयत् ततो रामस्य वृत्तान्तं सुग्रीवाय निवेद्य सः सख्यं च कारयामास तयोपावहसन्निधौ प्रतिज्ञे तदा रामो कनिष्यामि बालिनं दर्शयिष्यां वैदेहीं इत्यत्येन च संसृतम् सुग्रीवेनाथ रामाय भ्रातृवैरस्य कारणं निवेदितम् अशेषं च
बलाधिक्यं च तस्य तत् तक्षणं दुन्दुभे गायं सुग्रीवेण प्रदीक्षितं सुदूरं प्रेषयामास पादाङ्गुष्ठेन राघवः पुनश्च दश्चनेत्थां कालां बहुसमः स्वानेनैकेन शिष्येद सञ्चय किष्किन्धां प्राप्य सुग्रीवः ततो रामसमन्वितः जगर्जातीव संहृष्टः कोपयन् वानराधिपम् वालीनिकम्य सुग्रीवं समरे पीडयत् वृषं सोऽपि सम्भङ्गं सर्वाङ्गः भ्रातृवद्रावान्तिहम् नरेव च वालिनं क्षिप्रं तस्मै रोहितः हेममालितदो बाली तारयामि मिहितं हितं निरस्य कुपितो भ्रात्रा रणं चक्रे सदारुणम् बाणेन वालिनं रामो विद्वा भूमोर्नयपादयत् सोऽपि राम इति ज्ञात्वा देशं त्यक्त्वा दिवं ययौ पश्चादभन्नं सुसेवं समासस्य बहुसमः वानरान् अधिपतिं तिरस्तलः तदो माल्यवतः पृष्ठे रामो लक्ष्मण संयुतः उवास चतुरो मासान् विरह दुःखितः अथ रामस्य निर्देशात् लक्ष्मणो वानराधिपम् आनयत् प्लवङ्कैः सर्गम् हनुमत् प्रमुखैर्गिरम् सुग्रीवो राघवं दृष्ट्वा तदादस्य वानरान् युयुङ्क्तस्तीर्थमन्तिष्ठम् आसासो नगभवी तदो हनुमतः पानौ तदो रामो अङ्कुलीयकम् विश्वासाय तु वैदेह्याः तत्रुहित्वा च निर्ययौ चलो हनुमत्प्रमुखाः वानरा दक्षिणं दिशं गत्वा सीतां विचिन्वन्तः पर्वतं विन्द्यमाप्नुवत् अमयाद्विक्रमस्तत्र कपुः प्रायोगवेशनं ते अत्र सम्पादिना प्रोक्तां सीतावातां च शुश्रूषुः ततः प्राप्नु तन्वन्तम् अङ्गदाः प्लवङ्कमाः तं विलङ्कयितुं देशां न कच्छदम्भवत् स्मः प्रभावत् शापिः सदा जाम्बवत् उत्सुभिः
संवर्ततो मन्द्रादीपम् आरुरोह अनिलात्मजः। इति श्रीरामो दन्दे किष्किन्धाकाण्डः समाप्तः। सुन्दरकाण्डः अभिवाद्य सकलान् अमरान् पवनात्मजः रुबुलवेदकिरे दस्मात् श्रीलङ्कयुग अर्णवम् समुल्लङ्घ्य मैनाकं सुरसामभिवात्य च निहत्य सिंहिंकां निद्या पारं प्राप महोदधेः। लङ्कादिदेवतां हित्वा तां प्रविश्य नीलात्मजः सीतां विचिन्वन् अम्प्राप्तु निद्राणां निशिरावणम्। अपश्यं तत्र वैदेही विचिन्वन् तदः अतो भवनिकां गत्वा सीतां चिन्तां ततस्ततः। पातपं कञ्चिदारुह्य तत्फलाशैः सुसंवृतः आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन्। रावणस्तु तदाभ्यस्य मैथिलीं मदनाप्सितः भार्या मम ममेत्येवं बहुधा समयाचत। एषा तं निराकरो राममान्योपरेतात्मा रावणोदहंजयो। गते तु रावणे सीतां प्रलपन्तीं च मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददो चाङ्गुलीयकम्। तत्समादाय वैदेही विलप्य च पृशं पुनः चूडामणिं तदो तस्य हरे सा मारुते प्रियम्। विषादं कृता देवे दातवो रावणं गणे कृत्वा साम्येष्ययान्येन आस्वास्यत विनित्ययो। नीतिमांसोऽपि सञ्चिन्त्य भवञ्चोपवनं च तत् अक्षातिनि च रक्षांसि बहुनि समरे अवतीत्। सदगचक्रजिता युद्धे बद्धः पवननन्दनः प्रतापं रघुनाथस्य रावणाय निवेदयत्। रक्षोद्वेपतिलङ्कुलः सधुलङ्कमस्तेषदः दत्त्वा साकरमुत्तीर्य वानरान् समुभागम। स गत्वा वानरैः साकं राघवायात्मना कृतं निवेदयित्वा सकलं तदो चूडामणिं च तम्। इति श्रीरामो दन्दे सुन्दरकाण्डः समाप्तः। युद्धकाण्डः अदासङ्ख्यैः कपिगणैः सुग्रीव प्रमुखैः सह निर्ययोद्राघवस्तूर्णं तीरं प्राप महोदधेः। तदा विभीषणो प्राप्तोराममुपागम लङ्काधिपत्य अभ्यसिञ्चत् येनं रामो अरिमर्दिनः। उक्तमार्गः समुद्रेण तत्र सेतुं नलेन सह कारयित्वा तेन गत्वा सुवेलं प्राप पर्वतम्। ततो राघवनिर्दिष्टाः नीलमुख्याः प्लवङ्कमाः रुरुदु सर्वतो सा लङ्कां वृक्षपाणाय पाणयः। रावणस्य नियोगेन निर्गता
राक्षसान् प्रमुखान् मे सुष्टे सिंहविक्रमः सुग्रीवश्च हनुमांश्च तथा राघव लक्ष्मणौ राक्षसान् सुबहून् युद्धे जत्नुर्भीमपराक्रमाः रावणेस्तु ततोऽप्येत्य समरे रामलक्ष्मणौ ननाकनाकपाशेन नागारितो विमोचयत् रावणो विगतो युद्धे राघवेन पराजितः कुम्भकर्णं तदो वानरसङ्गं च पश्यन्त निशाचरम् ऐन्द्रेण अस्त्रेण रामो अपि निजगानरणे पृशम् ततो रावणसन्दिग्धो देवान्तकनरान्तकौ हनुमत्तङ्गदाभ्यां तु निकतोरणमूर्तिः अयादिकाय मायान्धम् मोदितवोहिनीम् अर्धयन्दमहाकायां लक्ष्मणश्च अवदीक्षरैः तदो रावणसंतिष्ठः चक्रजित्रा राघवौरणे ब्रह्मास्त्रेण च तौर्बत्वा वानरां च अवदीक्षरैः अदजाम्पवतो वाक्यात् गत्वा सौषधिपर्वतं मारुतेश्व औषधिस्तत्र कृत्वा कोपं सकारतः मृदरं समुत्पाद्य गृहे स पुनरागतः भासां सन्तेन वै सर्वान् साधवादीन जीवय रावणः कपिभिर्दग्धा पुरीं वीक्षय रूप अन्वितः ययुङ्क कुम्भकर्णस्य पुत्रौ हन्तुं च राघवौ अदात्ययन्तो तत्सैन्यं वीक्ष्य तौ बलशालिनौ कुम्भं रामो अवदित् बाणैः निकुम्भं सात्मजोरवे दापणेन प्रशोधितं क्रीडयन्तं कविबाणैः जहानो तेन राघवः ततः संदप्त हृदयो रावणो युद्धदुर्मतं प्रचोदयामास सूतं युद्धे हन्तुं च राघवौ नगरान्निर्ययो तूर्णम् इन्द्रजित्समसिञ्चयः मायातीतं विनिक्षिप्य सर्वेषां मोहनाय वैन् वानरोश्चवि पश्यस्तु हनुमन्तमुखेषु च जघानतीर्थं रङ्गेन स्थिरेण समितिञ्चयः युद्धं त्यक्त्वा ततः सर्वैः वानरैः सपरिवृतः दुःखितो हनुमांस्तत्र यत्र रामो अब्रजल्लहु उपगम्याब्रवीत् रामं हनुमान् निखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो
मोहमवापसः विवेशात्नोत संप्राप्य दृष्ट्वा रामं च मूर्च्छितं विष्य विष्ण विषण्णान् वानरान् नान् वाचा भवेत् अभवेत् मिथ्या विषादं संत्यज्य मिथ्या विषादं संयज्य जगन्नायक हे प्रभो शृणु मेहम् अभिहितं वाक्यं ध्यात्वा रावणिमानसम् दुरात्मना कृता माया राक्षसेन्द्रसुतेन वै कुम्पिदायासं होमं सुकर्तुं तेनार्जुना किला लक्ष्मणं च श्रेष्ठया मया सह समन्त्रिणा कृते सोमे तत्र विभुः अजेयो भवते भवति ध्रुवम् उवाच रामः सौमित्रीं राक्षसेन्द्रसुतं जहि गच्छेति शीघ्रं सुकृता रावणस्यानुजने सह लक्ष्मणस्तु तदा रामम् आमन्त्र्य स विभीषणः कुम्पिलां प्रापतूर्णम् इन्द्रजित् तत्र वर्तते लक्ष्मणो वेदयामास राक्षसान्तरसञ्चयैः कृत्वा चिरं तत्र युद्धं येन्द्रेणास्त्रेण वैरुषा शिरश्चिच्छेद सौमित्रिः दशाननुसुदस्य हि स सुतस्य वदं श्रुत्वा रावणसोभघर्षितः नष्टधैर्यो विह्वलाङ्को विललापाकुलेन्द्रियः निरर्थकं तु पञ्चन्म जल्पिदं च निरर्थकं येन समस्य पश्यामि तदाम्यन्त्रिजितं रणे क्वा गदे असि हतः सुर मानुषेण मथातिना पदातिना राज्यात् भ्रष्टेन दिनेन त्यक्त्वा मां पुत्र जीवितम् इन्द्रं जित्वा सुगं बद्ध्वा लङ्काम् आनीय वैबलात् आकरोत्स्वं प्रतापेन कारागृह निवासिनम् मोचयामास ब्रह्मस्वम् आदवायित्त अमराधिपं तात्सुखं पुत्रमां त्यक्त्वा ततः किं करिष्याम्यहं पुत्र क्व गच्छामि बदाधुना नय मां यत्र गन्तासि तत्र तेन विलम्बन्
लोकेषु त्वत्समो नास्ति भ्रातृभ्य पिता अस्म्यहम् असंयहम् अस्मयं पिता अस्मपितास्मयम् विद्याशया स्थितं पुत्रे गर्वितेन मयात्र हि दूर्मोक्ष वज्रे तं दृष्ट्वा च कुम्भकर्णकप्रभाववान् राक्षसान्तिकसाः सर्वे प्रमुखा अपि अनाद्यत्यतो तान् सर्वान् राक्षसान् प्रहृतानपि अवशष्ठ्यं बलं पुत्र सुखिनावस्थितं तव इत्येवं बहुधा तत्र विलप्य रावणः अन्तर्नियम्य दुःखानि कोपं चक्रे सुदारुणम् रथं ममोक्रे त्वं क्षिप्रं कुरु दयेशिनः त्वां दर्शनमन्तं निर्गमिष्याम्यहं गृहात् हत्युक्त्वा रथमारुह्य शीघ्रं सारथिवाहितं रामेण सह संकम्य युद्धं चक्रे सुदारुणम् राजरामो धर्मात्मा इत्युक्तो यदा रविः सहारयुद्धं गुमुलं देवावृते च गश्यते सीताहरणकात गोपात्रामोत्तरकृतां वरः अथ अगस्त्यस्य वनवाचात् रावणं लोककण्टकं जतान् रामो लक्ष्मीवान् ब्रह्मेणास्त्रेण तं रणे ब्राह्मेणास्त्रेण तं रणे मन्दोदरी वदं श्रुत्वा स्वर्तुप्रियधरस्य स विललाभरणं गत्वा पुररीव वृषातुरा विभीषणोऽथ रामेण सन्दिष्टसहस्रशतैः सकारदशनं तस्य रावणस्य तदायुषः अथ अग्निवचनात् सीतां रामो वीक्षय सुनिर्मलां सन्दिष्टे देववृन्दैश्च जघ्राक् पितृसन्निधौ तदेव युद्धं कर्म तत् सर्वलोकभयङ्करं सुदैत्याः कृते राम सा तु लक्ष्मी भवान् स्वभूः इत्येवं देवसङ्ख्ये च मुनिभिश्च अभिपूजितः लक्ष्मणश्च दोषात् रामो विश्वासमाययौ विभीषणस्य धर्मात्मा सत्यसन्ध उदारतिः कारयामास लक्ष्मीवान् अभिशेषणम्
तदा पुष्पकम् आरोग्य सख मैत्री जगत्पतिः वार्तानुजाभ्यां सहितः किष्किन्धां प्राप राघवः किष्किन्धावालिनेयः सर्वाः कविनाशितः त्याः सीता ऋतुकलात् पुष्पं विमानं सागतमारुहन् अथ अथ दशरथी अथ दाशरथी श्रीमान् भरतं दृष्टमिच्छया भरद्वाचाश्रमं प्राप्त तत्र तेन निवारितः भरतस्यं सुखं रामः प्रेषयामास मारुतिं रामस्य दर्शनात् तद्विप्रवेशं काक्षतो वृषम् तत्र तेन मुनीन्द्रेण सानुज सम्मुखतृणः समुच्य सन्तोष विवेशेनाथ रामोऽपि विधिपूजितः रामो अथ सह संगम्य भरतेनारिदातिना अयोध्यां प्राविशत् तूर्णं अभिनन्दितः अद अयोध्या निवासस्ते जना सर्वे अपि दोषिताः अभिगम्य ब्रुवन् रामं धन्या वयमिति ध्रुवम् साधकास्तुर्धनं दृष्ट्वा मयूराज यथा शिशुन् आस्ताद्य मातरसोषम् तदा प्रावुर्जना भुवि अथाभिषेकं रामस्य वसिष्ठाख्या मुदान्विताः सहिता मन्त्रिभिश्चक्रुः बसवो वासवं यथा अभिषेकोत्सवे सर्वे सुग्रीवाद्याः कवीश्वराः ययार्थं पूजिताश्चासन् सरकन्दाम् अभ्रभूषणैः विषेद्य मुक्तहारेण सीताया हनुमान् उदन् भुजेत् तथा देवे यया तीर्थ अवलोकने सर्वासां वानरीणां च कौसल्या पुत्रवत्सला भूषणैर्भीषयामास वस्त्रुचन्दनकुङ्कुमैः रामाज्ञाय सर्वेभिः सुग्रीवादिप्लवङ्कमाः किष्किन्धां देवरे कृच्छात् श्रीरामविरहातुरा अधिभक्तो हितजीवी लङ्कामरसाधकः अनुयात कामेन प्राप्यादि काशिनः विभीषणः पितुसिंहासनं प्राप्य भ्रातृभिः रामो यथा विष्णुस्त्रिविष्टपे लक्ष्मण अनुमते रामो उवराज्यं च दत्तवान् वरदाश्रमप्रमेयाय
प्राणात् प्रियतराय सः तद्भारते महात्मानः समार्य बहु सत्तमः के सातारो के चन्द्रः तदा वेद्युत्सवगते इति रामोदन्दे इतकाण्डः समाप्तः வெரி குட் அத உத்தரகாண்டக இல்ல நெக்ஸ்ட் முடிச்சிடலாம் மேடம் ரெண்டு முடிச்சிடலாம் இல்ல முடிக்கிறதுக்கு என்னன்னா அங்க ரெக்கார்டிங் ஆயிட்டு இருக்கு இல்லையாமா அவ அலோவ் பண்ண மாட்டா சரிங்க மேடம் ஓகே கிட எல்லாரும் சேர்ந்து முடிச்சிடல முடிச்சிடலாம் 2 நிமிஷம் தான் இவ்வளவு நேரத்துக்கு முடிச்சிடலாம் ஆமா சீக்கிரம் முடிஞ்சிடலாம் ராஜா उत्तरकाण्डः भार्यां रावण दूषिताम् यज्ञजनवादेन रामस्य मैथिलीं सत्त्वा अदर्वाल्मीकिः आनीयेन निजाश्रमम् अन्तर्वर्त्नीं समाश्वास्य तत्र ऋषिभिः पार्थितस्यात् राघवसेनयोगतः शत्रुघ्नो लवनं युद्धे निहत्यैनानपालयत् रामे हेमाय यज्ञं वितन्वति सीतां तस्मै प्राचोदतो संख्यमाना पुनश्चैवं रामेण जनकात्मजा भूम्या प्रातिदया दत्तं विवरं अधरामस्य निर्देशात् वनैकसः निमग्य संयुक्तेकं दत्त्वा दिवं ययुः शत्रुघ्नो निजं रूपमवापि मानुषं देवं युक्त्वा आरोग्यतम् इदं मन्दधिया मया समीक्ष्य निपुणैः संशोध्य परिगृह्यतां रणे हत्वा रावणं लोकान् वैकुण्ठः समां रक्षतु चिन्मयः इति श्रीरामोदन्दे उत्तरकाण्डः समाप्तः வெரி குட் எக்ஸலென்ட் மா நைஸ் அது என்ன தெரியுமா பிரிண்ட் எல்லாம் போயிடுச்சு மேடம் நிறைய புக்ல அதனால படிக்காம பிரிண்ட் கிளியரா இல்ல பிராக்டிஸும் போயிடுச்சு இல்லையாமா நடுவோட பிராக்டிஸ் இருந்தா நல்லா இருக்கும் பிகினிங்ல ரொம்ப சீக்கிரம் ஆரம்பிச்சிடணும் அப்போ கரெக்டா இருக்கும் ஆமா 1:30 1:40 பண்ணலாம் இல்ல இப்ப 2 மணிக்கே ஆரம்பிச்சுட்டேனா கரெக்டா ஆரம்பிக்கணும் ஆமா மேடம் இது பரவாயில்ல 3:10 தான் இருக்கு பரவாயில்ல லைக் ஆனா இது கொஞ்சம் 10 ஆகுதுனாக்க ரெக்கார்டிங் இல்லையாமா இன்னொருத்தர் அப்புறம் பண்ணுவா நம்ம டைம் எடுத்தாக்க ஜாஸ்தி அதனால்தான் வேற என்ன சரிம்மா ரொம்ப நல்லா இருந்தது ஓகேம்மா தேங்க்யூம்மா இன்னும் ஒரு நாளைக்கு பண்ணலாம் இது மாதிரி கொஞ்சம் இன்னும் கரெக்ஷன் பண்ணும் அவாவா அந்த பண்ணிட்டாக்க சரியாயிடும் தப்பா படிச்சா நல்லா இல்லை இல்லையாம்மா ஓகே தேங்க்யூம்மா
மேம் பகவத்கீதா ஒரு நாள் வச்சுக்கலாம் மேம். Thursday சூப்பரா எடுக்கலாம். இப்ப நீங்க முடிங்கோ, இதுக்கப்புறம் ரெக்கார்டிங் ஆஃப் பண்ணிட்டு பேசுறேன். சரி. பிரஜாபியாः சொல்லுங்க. लोकाः समस्ताः सुखिनो भवन्तु. Excellent.